अथ तृतीयोऽध्यायः श्रीदत्तावतारः। नामधारक उवाच, त्रय्यात्मासौ कुतो जातो भूमौ नर इवेश्वरः, यं ब्रवीषि परं ब्रह्म तन्मे शुश्रूषवे वद। सिद्ध उवाच, धन्योऽस्यनुग्रहीतोऽसि यत्ते भक्तिरधोक्षजे, सञ्जाता भवबन्धघ्नि हर्षो मेतीव वर्धते। कोऽपि गां पर्यटन्तं मां न पृच्छति गुरोः कथाम्, त्वयाद्य भक्तचन्द्रेण बोधाब्धिर्मे प्रपूरितः। अनन्ता सन्त्यनन्तस्य लीलाः प्रश्नमृते पिताः, न वक्तुर्यान्ति निजधी परिणामावधिं स्मृतिम्। कलौ तु नास्ति कामर्त्यास्तत्कथाश्रवणात्मकम्, प्लवं तर्तुं भवाब्धिं नो विदुर्मज्जन्त्यतोऽत्र ते। यत्राम्ववित्तु तृष्णोर्मिर्ग्रहाः कामादयो ध्वनिः, भोगोपारेत्र नौस्त्वेषा गुरुर्नेता कृपामरुत्। तस्माद्दिष्ट्या साधनानि प्राप्तान्यत्राप्ययत्नतः, तरिष्यसि भवाब्धिं स्रागतो वक्ष्ये कथाशृणु। इत्युक्त्वामरजा भीमा संगमे ह्युपविश्य सः, गुर्वधिष्ठितकल्पद्रुमूले स्मै प्राहसत्कथाः। मुमुक्षुभेषजं मुक्तजीवनं विषयिष्टदं, श्रीगुरोश्चरितं वाग्हृद्दूरत्वाद्वच्मितेऽल्पकम्। जगत्येकार्णवीभूते शेषतल्पश्रितोस्पृहः, नारायणो जगत्स्रष्टुं मायामुद्भाव्यसोऽण्डजम्। स्रष्टारं व्यसृजत्सृष्ट्यै सप्तर्षींसोऽपि मानसान्, तत्रैको त्रिस्तपस्वीशो यस्याभूद्भगवान् सुतः। ऋषेरत्रेस्तपोऽर्थस्य पातिव्रत्य विभूषिता, आसीद्भार्या न सूयाख्या त्रिलोक्यां विश्रुता सती। जातोर्वी मृदुलार्काग्निशीतौ मन्दो मरुद्भिया, तस्या देवाः पदापाय भ्रान्त्या पुश्शरणं हरिम्। एकदा नारदोऽप्येत्य तद्धर्मान् ब्रह्मविष्णवजान्, प्राब्रवीन्नेदृशी साध्वी सर्वदाभ्यागतप्रिया। इत्युर्षेर्वाक्यमाकर्ण्य विषीदन्त्य उपस्थिताः, तद्देव्यो सह मानाद्राग् बभूवुमूर्च्छिता भृशम्। पतिव्रता मानिनीस्ताः सावित्री श्रीश्वरीस्त्रयः, आश्वास्यातिथिवद्भूत्वा रोषाच्छप्तुं सतीं ययुः। पतिव्रता पितान् दृष्ट्वा स्वाश्रमाभ्यागतान् सुरान्
प्रत्युद्गत्वा समानीयस्वासने सन्न्यवेशयत्। वीजितान् कृतपच्छौ चान् सूपविष्टान् जगौ सति। स्वागतं वोद्य किं कार्यं मुनिस्तु तपसे गतः। त ऊचु साध्विनो विद्मस्तपस्सक्तमना मुनिः। कदा यातीत्यतो देहि क्षुधितेभ्योऽन्नमाश्वलम्। इति श्रुत्वा गिरस्तेषां तथेत्युक्त्वा गृहं गता। पात्राण्यासाद्य तेभ्योऽन्नं परिविष्टं न्यवेदयत्। त आहुः साध्विनो देहि नग्ना भूत्वेत्यपेक्षितम्। नेदं चेद्रोचतेऽन्यत्र गच्छामः क्षुधिता इतः। तच्छ्रुत्वापि प्रहस्यैषा ऋषेः सङ्गात्तपस्विनः। पूताया मम कामेन किं भवेच्चेत्तथा कृते। शप्त्वा गच्छन्ति विमुखा महान्तो मीममात्मजाः। इति स्वगतमुद्भाव्य तथेत्युक्त्वांशुकं जहौ। तदैव ते भवन् बाला निर्विकारा अपीश्वराः। जगत्सृडीश्वरहराः पातिव्रत्यप्रभावतः। तान् सा तथा विधान् प्रेक्ष्य सचित्रा भूद्धृतांशुका। पयः प्रसूत्या इवास्यास्तदालं स्तनतोऽस्रवत्। सपद्येवाद्भुताविष्टा प्रेम्णा हृष्टतनूरुहा। प्रत्येकं पाययामास क्षीरं तेऽपि पपुर्मुदा। जगदुत्पत्तिकरणसुश्रान्त इव विश्वसृट। पीत्वा पतिव्रतास्तन्यं परमां शान्तिमाययौ। विश्वंभरो विश्वरक्षाक्रियात्रस्त इवामलम्। पतिव्रतापयः प्राश्य पीनां विश्रान्तिमाविशत्। हरस्तु विश्वसंहारकर्मतष्ट इव क्षणात्। सत्यौधस्याशनात् तृप्तः पुष्टिवर्धनतां ययौ। स्वधर्मज्ञात तत्सत्त्वा पाययित्वा पितान्पयः। सा जगौ तत्कथोद्घातं प्रेम्णा विन्यस्य पालके। अत्रान्तरे वनादेत्य श्रुतगीतः सती मुखात्। सर्वं श्रुत्वेश्वरान् ज्ञात्वा ध्यानान्नत्वास्तु वन्मुनिः। विश्वसर्गस्थितिप्रान्तनिदानं विश्वसाक्षिणम्। विष्णुं विश्वमयं वन्दे विश्वाद्यं विश्वसङ्ग्रहम्। तपस्तप्तं यदर्थं सत्त्वमेकोऽपीशलीलया। त्रिधा भूत्वात्मनात्मानं स्वैर्गुणैरमयस्युत। अध्यारोपापवादाभ्यां समुद्भूतं जगत्ततः। अहं ममाभिमानेन पार्थक्यं त्वस्य नापरम्। इति स्तुवति तस्मिंस्ते पालके बालरूपतः। स्थिता अप्याद्य रूपैस्वैस्थित्वोचुस्तं वरं वृणु।
सप्राह साध्वीं सुभगे ब्रह्म विष्णुमहेश्वराः त्वद्भक्त्याप्ता मनो दूरा अतो भीष्टं वरं वृणु साप्याह सुतपसृष्ट्यै त्रिधा भूतेन वै भवान् सृष्टो मुना मुमेवातः पुत्रत्वेन वृणोत्वजम् ऋषिः सोऽपीदमेवेष्टं मत्वा वव्रे तदेव हि विष्णुः सर्वात्मनाहं ते मया दत्तः किलाब्रवीत् पतिव्रता प्रभावोऽयं बाला भूत्वेश्वरा स्थिताः स्वस्वप्राग्रूपतोऽप्येते स्वं स्वं स्थानं ययुस्त्रयः पृथङ् नामानि बालेभ्यो ददौ तेभ्योऽर्थविन्मुनिः पूर्णत्वेन मयाहं ते दत्त इत्युक्तवान् स्वयम् भगवानिति नाम्नैनं मुनिर्दत्तं चकारसः ब्रह्मांशं चन्दनाच्चन्द्रमौग्र्यं दुर्वाससं तथा त्रयाणामप्ययं साक्षाद्दत्तस्तु भगवान् स्वयम् श्रुत्यन्विष्टाङ्घ्र्यब्जरेणुः सच्चिदानन्दविग्रहः सदेष्टयोगसंविद्ध स्मृतिगामी क्षणे क्षणे चण्डोऽप्यन्योऽनुग्रहाशीश्चन्द्रो जननवर्धनः दुर्वासशापमाश्रित्य भूदेवार्थमनन्तशः धृत्वावतारान् कार्यान्ते लीलाकायाञ्जहात्यजः परानुग्रहकार्यार्थमवतीर्णस्वयं किल दत्तरूपेण कार्यस्य नित्यत्वान्नामुमत्यजत् नामधारक उवाच कुतो दुर्वाससाशप्तशापो व्यक्ते कथं वद लग्नः परावरे मुम्मे संशयं छेत्तुमर्हसि सिद्ध उवाच भक्ताधीनतया त्वेष भगवान् भक्तिभावनः अव्यक्तोऽप्यस्ति सुव्यक्तः पूर्णातोऽत्र सहिष्णुता पुराम्बरीशनामैको भक्तो भागवतोत्तमः एकादशी व्रतपर आसीदभ्यागतार्चकः एकदा व्रतभङ्गाय पारणाहे तदालयं चण्डः प्राप्याह दुर्वासा भोजनं मेऽर्पयेति च दास्यामीत्युक्तवत्यस्मिन् गत्वा स्नातुं नदीमरं छिद्रान्वेषी तत्र तस्थौ तरितुं पारणाक्षणम् सोऽप्यभुक्ते मुनौ भोज्यं नान्यथा व्रतभङ्गभीः तीर्थात्तु भयसिद्धिर्म इति मत्वा पपौ जलम् तदैत्याह मुनिः पीतं हित्वा मां क्षुधितं यतः दुर्भगानेन दोषेण भ्रमिष्यसि भवे भवे इत्युक्तः सोऽप्यजम्भीतो दध्यौ स्वकुलदैवतं
स्वदासजीवनं विष्णुं सोऽप्यागत्याह तं मुनिम्। मुने मोघं न ते वाक्यं शापं देहि तमेव मे, नायं सोढुं प्रभुर्भक्तवात्सल्यान्मे सहिष्णुता। इत्याकर्ण्य मुनिर्मत्वा भुव्ययं दुर्लभो नृणाम्, अम्बरीष प्रभावेण शापसंबंधकारणात्। भविष्यत्यत्र सुलभस्तच्छपाम्येन मित्यसौ, तं शशापाप्यजशापाद् बहुधावतरत्यजः। अस्यावतारा मत्स्याद्याः पुराणोक्ता हि विश्रुताः। द्विवारमाविरासीत् स दीनान् त्रातुं जनान् कलौ, अद्यापि तौ कामदौ स्तः पामरागोचरौ कलौ। यतकालकलौ द्राक्षं सिद्धेन्नान्यदतो वितः। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे सिद्धनामधारकसंवादे श्रीदत्तावतारनिरूपणं नाम तृतीयः अवधूतचिन्तन श्रीगुरुदेवदत्त।